श्री शिवरक्षा स्तोत्रम। प्रिय भक्तों, इस संपूर्ण ब्रह्मांड में भगवान शिव ही एकमात्र ऐसे देव हैं जो नित्य और अजन्मा हैं। भगवान भोलेनाथ अजर एवं अमर हैं। इनके आदि और अंत किसी को भी पता नहीं है। इसीलिए तो भगवान देवों के देव महादेव को अनंत भी कहा जाता है। शास्त्रों में भगवान शिव के बारे में कहा गया है कि अस्मात् परम ना परमस्ति किंचित, अर्थात जो इस संपूर्ण ब्रह्मांड के सर्वोपरि परात्पर तत्व हैं, जिनके परे और कुछ भी नहीं है, वो ही तो भगवान शिव कहलाते हैं। भगवान भोलेनाथ को सत्यम शिवम सुंदरम भी कहा जाता है। जो एकमात्र संपूर्ण ब्रह्मांड में सत्य है वही शिव है और वही परम सुंदर है। अगर आप किसी भी प्रकार के कष्ट, दुख, रोग या भय से पीड़ित हैं तो पूर्ण आस्था के साथ में, नित्य श्रद्धा और भक्ति के साथ में शिव रक्षा स्तोत्र का पाठ अवश्य श्रवण करें। आपके हर सपने पलक झपकते ही साकार हो जाएंगे। जीवन के हर क्षेत्र में आपको भगवान भोलेनाथ की कृपा से सफलता प्राप्त होने लगेगी। सभी प्रकार के दुखों का, विपत्तियों का और रोगों का नाश हो जाएगा। आइए पूर्ण भाव भक्ति के साथ में भगवान भोलेनाथ के इस पावन स्तोत्र को श्रवण करते हैं। श्री गणेशाय नमः। श्री शिवरक्षा स्तोत्रम विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारात्रं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसिति कंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जाननी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधु शर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः। भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्री सांब सदाशिवार्पणमस्तु। चरितं देवदेवस्य
महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्।
श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने
शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर् मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः
भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये
दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जान्नी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां
रक्षां यः सुकृति पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु
जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता, गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धु, सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्, सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये, दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः, नयने मदनरध्वंसी कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्, मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु, कन्धरांसिति कन्धरः। श्रीकण्ठः पातु मे कण्ठं, स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता, करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु, जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु, कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त, शरणागतवत्सलः। उरुमहेश्वरः पातु, जाननी जगदीश्वरः। जङ्घे पातु जगत्कर्ता, गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धु, सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्, सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये, दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः, भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्, प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम्, अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं, शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरशिरः पातु, भालमर्धेन्दुशेखरः। नयने मदनरध्वंसी, कर्णौ सर्पविभूषणः। घ्राणं पातु पुरारातिर्, मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु, कन्धरांसिति कन्धरः। श्रीकण्ठः पातु मे कण्ठं, स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता, करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु, जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु,
कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु शर्वाङ्गानि सदा शिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु शर्वाङ्गानि सदा शिवः एतां शिवलोपेतां रक्षां यः सुकृति पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता
करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु
कन्धरांसिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारात्रिं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसिति कन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरस्य रः पातु भालमर्धेन्दुशेखरः नयने मदनरध्वंसी कर्णौ सर्पविभूषणः
घ्राणं पातु पुरारात्रं मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरांसितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जाननी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु शर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भूत्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यैस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् श्रीशाम्ब सदाशिवार्पणमस्तु।